ब्रह्माद्यमर प्रार्थितराम् चण्डकिरणकुलमण्डनराम् श्रीमादशरथनन्दनराम् कौसल्या सुखवर्धनराम् विश्वामित्रप्रियधनराम् घोरताटकाघातकराम् मारीचादिनिपातकराम् कौशिकमखसंरक्षकराम् श्रीमदहल्योद्धारकराम् गौतममुनिसम्पूजितराम् सुरमुनिवरगणसंस्तुतराम् नाविकधावितमृदुपदराम् मिथिलापुरजनमोहकराम् विदेहमानसरञ्जकराम् त्र्यम्बककार्मुकभञ्जकराम् सीतार्पितवरमालिकराम् कृतवैवाहिककौतुकराम् भार्गवदर्पविनाशकराम् श्रीमदयोध्यापालकराम् शुद्ध ब्रह्मपरात्परराम् कालात्मक परमेश्वरराम् शुद्ध ब्रह्मपरात्परराम् कालात्मक परमेश्वरराम् अगणित गुणगणभूषितराम् अवनीतनया कामितराम् नागाचन्द्रसमाननराम् पितृवाक्याश्रितकाननराम् प्रियगुहविनिवेदितपदराम् तच्छालितनिजमृदुपदराम् भरद्वाजमुखानन्दकराम् चित्रकुटाद्रिनिकेतनराम् दशरथसन्ततचिन्तितराम् कैकेयीतनयार्थितराम् विरचितनिजपितृकर्मकराम् भरतार्पितनिजपादुकराम् दण्डकवनजनपावनराम् दुष्टविराधविनाशनराम् शरभङ्गसुतीक्ष्णाचितराम् अगस्त्यानुग्रहवर्धितराम् गृध्राधिपसंसेवितराम् पञ्चवटीतटसुस्थितराम् शूर्पणखातिविधायकराम् खरदूषणमुखसूदकराम् सीताप्रियहरिणानुगराम् मारीचात्मिकृदाशुगराम् विनष्टसीतान्वेषकराम् गृध्राधिपगतिदायकराम् शबरीरत्नफलाशनराम् कबन्धबाहुच्छेदनराम् हनुमत्सेवितनिजपदराम् नतसुग्रीवाभीष्टदराम् गर्वितवालिसंहारकराम् वानरदूतप्रेषकराम् हितकरलक्ष्मणसंयुतराम् कपिवरसन्ततसंस्मृतराम् तद्गतिविघ्नध्वंसकराम् सीताप्राणाधारकराम् दुष्टदशाननदूषितराम् शिष्टहनुमद्दूषितराम् सीतावेदितककवनराम् कृतचूडामणिदर्शनराम् कपिवरवचनाश्वासितराम् रावणनिधनप्रस्थितराम् वानरसैन्यसमावृतराम् शोषितशरदेशार्थितराम् विभीषणाभयदायकराम् पर्वतसेतुनिबन्धकराम् कुम्भकर्णशिरच्छेदकराम् राक्षससङ्घविमर्दकराम् अहिमहिरावणचारणराम् संहृतदशमुखरावणराम् विधिभवमुखसुरसंस्तुतराम् हस्तितदशरथवेक्षितराम् सीतादर्शनमोदितराम् अभिषेक्तविभीषणनतराम् पुष्पकयानारोहणराम् भरद्वाजाभिनिषेवणराम् भरतप्राणप्रियकरराम् साकेतपुरीभूषणराम्
सकल स्वीय समानतराम् रत्नलसत्पीठास्थितराम् पट्टाभिषेकालङ्कृतराम् पार्थिवकुलसम्मानितराम् विभीषणार्पितरङ्गकराम् ईशकुलानुग्रहकरराम् सकल जीव संरक्षकराम् समस्तलोकाधारकराम् शुद्ध ब्रह्म परात्परराम् कालात्मक परमेश्वरराम् शुद्ध ब्रह्म परात्परराम् कालात्मक परमेश्वरराम् आगत मुनिगण